ओम उचले वंदा ह ओम अथर्व बिप्राद सुप्रणाम वदा वस्ते वित्रेणा स्मूर्धम चित कृतवा तत्वा यामीशना श्री पूर्ण श्री सुबकल शेष वर्णा नेव योगः ओम तो आयमि ब्राह्मण वंदमानस्त शातयज माया विलेय एला मानो ये देव आदिमद्वे वत्सिंगो यतिले यत वद वस्ते आधिना चित्मा पोमि वस्रेता त्रिgunaदि चित्नरदे पोषण रेणा सुत्ना वदाम मदंतना ओम ब्रह्मा देव majanus

आत्मीयर नमस्कार ज्योतिष दारदीप यूट्यूब चानल स्वागत नम ಜ್ಯೋತಿಷ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡ್ರಿ ಹಂಗ ಶೇರ್ ಮಾಡಿರಿ ಲೈಕ್ ಮಾಡಿರಿ ಅಭಿಪ್ರಾಯಗಳನ್ನು ಕಮೆಂಟ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ತಿಳಿಸ್ರಿ ಮುಂದಿನ ನೋಟಿಫಿಕೇಶನ್ಗಾಗಿ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ತಪ್ಪದ ಕ್ಲಿಕ್ ಮಾಡಿರಿ महं शरणं गतः श्रीनाथकमलपत्राक्ष गोविन्दमधुसूदन मत्पुत्रफलसिद्ध्यर्थं भजामि त्वां जनार्दन कन्यं पिबन्तं जननीमुखाम्बुजं विलोक्य मन्दस्मितमुज्ज्वलाङ्गम् पृषन्तमन्यस्तनमङ्गुलीभिः वन्दे यशोदाङ्कगतं मुकुन्दम् यातेऽहं पुत्रसन्तानं भवन्तं पद्मलोचन देहि मे तनयं कृष्ण स्वामहं शरणं गतः अस्माकं पुत्रसम्पत्तेः चिन्तयामि जगत्पते शीघ्रं मे देहि दातव्यम् भवता जगन्नाथ श्रीपते पुरुषोत्तम कुरुमां पुत्रदत्तं च कृष्णदेवेन्द्रपूजित कुरुमां पुत्रदत्तं च प्रियनन्दन मह्यं च पुत्रसन्तानं दातव्यं भवता हरे वासुदेवजगन्नाथ गोविन्ददेवकीसुत देहि मे तनयं राम प्रियनन्दन पद्मपत्राक्ष गोविन्द विष्णो वामन माधव देहि मे तनयं सीता प्राणनायक राघव कञ्जाक्षकृष्णदेवेन्द्र

अस्माकं तत्प्रकारेण तनयं देहि माधव भवदीयपदां भोजे चिन्तयामि निरन्तरं जेहि मे तनयं सीता प्राणवल्लभराघव राममत्काम्य भरत पुत्रोत्पत्तिफलप्रद जेहि मे तनयं सीता कमलासनवन्दितरामराभवसि तेष लक्ष्मणानुजदेहि मे भाग्यवत्पुत्रसन्तानं दशरथात्मज श्रीपते देवकी गर्भसञ्जात यशोदाप्रियनन्दन देहि मे तनयम् राम गोपबालकनायक कृष्णमाधव गोविन्द वामनाच्युतशङ्कर देहि मे तनयं श्रीश गोपपालकनायक गोपपालमहाधन्य माधव देहि मे तनयं कृष्ण वासुदेव जगत्पते दिशतु दिशतु पुत्रं देवकी देवकीनन्दनोऽयं दिशतु दिशतु शीघ्रं भाग्यवत्पुत्रलाभम् दिशतु दिशतु श्रीशो राघवो रामचन्द्रः दिशतु दिशतु पुत्रं वंशविस्तारहेतोः दीयतां वातु देवेन तनयो मत्प्रियस्तुतः कुमारो नन्दनसीतानायकेन सदा मम राघव गोविन्द देवती सुतमाधव देहि मे कमयं श्रीश सोपबालकनायक वंशविस्तारकं पुत्रं देहि मे मधुसूदन सुतं देहि सुतं देहि वामहं शरणं गतः मयाभीष्टसुतं देहि संसारे माधवाच्युत सुतं देहि सुतं देहि वामहं शरणं गतः चन्द्रार्कल्पपर्यन्तं तनयं देहि माधव सुतं देहि सुतं देहि स्वामहं शरणं गतः विद्यावन्तं बुद्धिमन्तं श्रीमन्तं तनयं सदा देहि मे तनयं कृष्ण देवकीनन्दनप्रभो नमामि त्वां पद्मनेत्र सुतलाभाय कामदं मुकुन्दं पुण्डरीकाक्षं गोविन्दं मधुसूदनम् भगवन् कृष्णगोविन्द सर्वकामफलप्रद देहि मे तनयन् स्वामिन् स्वामहं शरणं गतः स्वामिन् त्वं भगवन् राम कृष्णमाधवकामद देहि मे तनयन् नित्यं स्वामहं शरणं गतः तनयन् देहि गोविन्द कञ्चाक्षकमलापते सुतं देहि सुतं देहि वामहं शरणं गतः पद्मापते पद्मनेत्र न जनकप्रभो सुतं देहि सुतं देहि वामहं शरणं गतः खड्ग शङ्खचक्रगदाख्गशार्ङ्गपाणे रमापते देहि मे तनयं कृष्ण स्वामहं शरणं गतः राजीव राजीवपत्रलोचन सुतं मे देहि देवेश पद्मपद्मानुवन्दित राममाधवगोविन्द देवकीवरनन्दन रुक्मिणीनाथ सर्वेश नारदादिसुरार्चित वासुदेव जगत्पते देहि मे तनयं श्रीश गोपपालकनायक वल्लभ प्रभो देहि मे तनयं कृष्ण वामहं शरणं गतः गोपिकार्जितपङ्केज मरन्दासक्तमानस देहिने तनयं कृष्ण वामहं शरणं गतः रमाहृदयपङ्केज लोलमाधव कामद ममाभीष्टसुतं देहि वामहं शरणं गतः वासुदेवरमानाथ दातानां मङ्गलप्रद देहि मे तनयं कृष्ण स्वामहं शरणं गतः कल्याणप्रद गोविन्द मुरारे मुनिवन्दित मे तनयं कृष्ण स्वामहं शरणं गतः पुत्रप्रदमुकुन्देश रुक्मिणीवल्लभप्रभो देहि मे तनयं कृष्ण स्वामहं शरणं गतः पुण्डरीकाक्षगोविन्द जगत्पते देहि मे तनयं कृष्ण स्वामहं शरणं गतः दयानिधे वासुदेव मुकुन्दमुनिवन्दित देहि मे तनयं कृष्ण स्वामहं शरणं गतः पुत्रसम्पत्प्रदातारं गोविन्दं देवपूजितं वन्दामहे सदा कृष्णं पुत्रलाभप्रदायिनं कारुण्यनिधये वल्लभाय मुरारये नमस्ते पुत्रलाभार्थं देहिने तनयं विभो नमस्तस्मै रमेशाय रुक्मिणीवल्लभाय वल्लभायते देहिने तनयं श्री च नमस्ते वासुदेवाय नित्यश्रीकामुकाय च पुत्रदाय च सर्पेन्द्रशायिने रङ्गशायिने रङ्गयिन्द्रमनाथ मङ्गलप्रदमाधव देहि मे तनयं श्रीठ गोपपालकनायक दासस्य मे सुसन्देहि राघव सुतं देहि देहि पुत्रं देहि रमापते यशोदा तनया भीष्ट सदा देहि मे तनयं कृष्ण वामहं शरणं गतः जनार्दन देहि मे तनयं कृष्ण वामहं शरणं गतः नीतिमान् भनवान् पुत्रः विद्यावांश्च प्रजापते भगवन् स्वकृपायाश्च वासुदेवेन्द्रपूजित यः पठेत्पुत्रशतकं सोऽपि तत्पुत्रवान् भवेत् श्रीवासुदेव कथितं श्रोत्ररत्नं सुखाय च जपकाले पठेन्नित्यं पुत्रलाभधनं श्रियम् ऐश्वर्यं राजसम्मानं सद्यो याति न संशयः thank mm -hmm. you